श्रीसूक्तं हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्राविरमीं लक्ष्मीं जातवेदो महावह त्वामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां रणमिन्देयं कामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यमस्तिनाद प्रबोधिनीं श्रियं देवीमुपहूय श्रीमां देवीर्जुष्यतां कांसस्मिन्ता हिरण्यं प्राकारार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मेस्तां पद्मवर्णां तामिह भवे श्रियं चन्द्रां प्रभासां यशिषां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्य लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तप्सोधिजातो वनस्पतिस्तरुषोत बिल्वः तस्य फलानि तप्सनदन्तु मायन्तरयश्च भया लक्ष्मी उपेतु मां देवसखा कीर्तिश्च मणिनास प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कृतिं वृद्धिं ददातु मे शुक्तिपासामलां ज्येष्ठमलक्ष्मीं नाशियम्यम् अभूतिं समृद्धिं च सर्वान् निगृहीत मे गृहात् गन्धद्वारान्ध्रन्दर्शनित्यपुष्टान् कर्षणीम् ईश्वरी सर्वभूतानां तामिह पवे श्रियं मनसा काममाकुतिं